उत्सीदेयुरिमे लोकाः उत्सीदेयुरिमे लोकाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं न कुर्यां कर्म चेदहं न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्यां शङ्करस्य च कर्ता स्यां शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः उपहन्यामि माः प्रजाः उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहम् उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहम् उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः।